नमस्कार। संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पूर्व पाठों में हमने लट लकार में कर्तरी, कर्मणि और भावे प्रयोग कैसे होते हैं ये जान लिया है। इस पाठ में उसका स्मरण करेंगे और अन्य एक लकार में इनका प्रयोग जान लेंगे। नमस्कारः। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं कर्मणि प्रयोगे लृट् लकार रूपाणि ज्ञातवन्तः। यथा पठिष्यते, लेखिष्यते, करिष्यते, पतिष्यते, दास्यते, पास्यते, स्थापयिष्यते, चोरयिष्यते इत्यादीनि रूपाणि। तथैव भवन्तः एतेषां प्रयोगमपि सम्यक् कर्तुं ज्ञातवन्तः। यथा मूर्खेण निन्दिष्यते, शिक्षकेण पाठः पाठयिष्यते, चोरेण पेटिका उद्घाटयिष्यते, संगीतकारेण गीतं गास्यते, भीमेन पानीयं पास्यते, आपणिकेन वस्तु दास्यते इत्यादीनि वाक्यानि अपि भवन्तः जानन्ति एव। इदानीम् एकवारं पुनस्मरणं कुर्मः। पुनस्मरणे साहाय्यार्थम् एकं फलकं कृष्णफलके स्थापयिष्यामि। तद् दृष्ट्वा भवन्तः वाक्यानि वदन्तु। वदन्ति वा? अस्तु, वदामः। समीचीनम्। एकम् उदाहरणं दर्शयामि। सस्यं शीघ्रं वर्धते, सस्येन शीघ्रं वर्धिष्यते। एवं क्रमेण भवन्तः परिवर्त्य वदन्तु। बालः क्रमशः एधते, बालेन क्रमशः एदिष्यते। अहं समारोहे भाषे, मया समारोहे भाषिष्यते। जनाः भृशं मोदन्ते, जनैः भृशं मोदिष्यते। त्वम् अस्य परिणामम् ईक्षसे, त्वया अस्य परिणामः ईक्षिष्यते। वृक्षस्य शाखाः कम्पन्ते, वृक्षस्य शाखाभिः कम्पिष्यते। सीता लज्जते, सीतया लज्जिष्यते। आकाशे ताराः शोभन्ते, आकाशे ताराभिः शोभिष्यते। अधिवक्तारः अपराधिनं शङ्कन्ते, अधिवक्तृभिः अपराधी शङ्किष्यते। अधिवक्तृभिः अपराधी शङ्क्यते। पुनः एकवारम्। अधिवक्तारः अपराधिनं शङ्कन्ते, अधिवक्तृभिः अपराधी शङ्किष्यते। उत्तमम्। भारतस्य कीर्तिः राजते, भारतस्य कीर्त्या राजिष्यते। बहु समीचीनं। भवन्तः लृट् लकारं सम्यक् कर्मणि रीत्या प्रयोक्तुमपि समर्थाः जाताः। इदानीम् अन्यम् एकं प्रयोगं कुर्मः। एकं फलकं स्थापयिष्यामि भवतां साहाय्यार्थं। तत्र वाक्यस्य परिवर्तनं कुर्मः। तस्य संशयः जायते, परिवर्त्य वदन्तु। तस्य संशयेन जनिष्यते। समीचीनम्। पक्षिणः वेगेन डयन्ते, पक्षिभिः वेगेन डयिष्यते। त्वं कीर्तिं
कामयसे त्वया कीर्तिः कामयिष्यते त्वया कीर्तिः कामयिष्यते पुनः वदन्तु त्वया कीर्तिः कामयिष्यते अहं भयेन कंपे मया भयेन कंपिष्यते उत्तमम् वनिताः त्रपन्ते वनिताभिः त्रप्स्यते वने वृक्षाः वर्धन्ते वने वृक्षैः वर्धिष्यते पुनः एकवारं वने वृक्षैः वर्धिष्यते एते सम्यक् भाषन्ते एतैः सम्यक् भाषिष्यते शिशुः मधुरं प्राप्य मोदते शिशुना मधुरं प्राप्य मोदिष्यते युवां किमर्थं शङ्केथे युवाभ्यां किमर्थं शङ्किष्यते वयम् अपमानं न सहामहे अस्माभिः अपमानः न सहिष्यते मनसि उद्वेगः जायते मनसि उद्वेगेन जनिष्यते रणे वैरिणः म्रियन्ते रणे वैरिभिः मरिष्यते भवन्तः कर्मणि प्रयोगे लृट् लकार रूपाणि तस्य प्रयोगञ्च सम्यक् ज्ञातवन्तः इदानीं कर्मणि प्रयोगे लङ् लकारस्य रूपाणि प्रयोगाश्च कथं भवन्ति इति चिन्तयामः कानिचन वाक्यानि वदामि सावधानेन शृण्वन्तु तेन क्रीडाङ्गणे अक्रीड्यत शिक्षकेन पाठः अपठ्यत चोरेण धनम् अचोर्यत मार्जालेन मूषकः अभक्ष्यत वृद्धया पादाभ्याम् अगम्यत एतादृशानि वाक्यानि वयं श्रुतवन्तः इदानीं वाक्यद्वयं लिखामि सावधानेन पश्यन्तु अत्र अक्रीड्यत अचोर्यत इति लङ्लकारे कर्मणि प्रयोगे क्रियापदद्वयमस्ति छात्रेण क्रीडाङ्गणे अक्रीड्यत चोरेण धनम् अचोर्यत एतस्य रूपस्य निष्पत्तिः कथं भवति इति पश्यामः अक्रीड्यत इत्यत्र धातुः क्रीड एतस्य लङ्लकार इति कारणतः अडागमः भविष्यति तदर्थं सर्वदा अडागमः आरम्भे धातोः आरम्भे अ धातुः यत इदानीं रूपम् अक्रीड्यत अक्रीड्यत इति कर्मणि प्रयोगे लङ्लकार रूपम् एवमेव अचोर्यत इत्यत्र किञ्चिदेव विश्लेषणं कुर्मः अचोर्यत इत्यत्र चुर् इति धातुः चुरस्तेये तस्य अडागमः आदौ यत इति आत्मने लङ्लकारे आत्मनेपदरूपम् अत्र चुर इत्यस्य
गुणादिकं भवति तदा रूपम् अचोर्यत। लङ् लकारे कर्मणि मध्ये अचोर्यत इति रूपम्। एवमेव गम धातोः किं रूपं स्यात् ऊहां कुर्मः। गम इति धातुः अडागमः, पुनः यत रूपं किं भवति अगम्यत। एवं लङ् लकारे कर्मणि रूपम् अगम्यत, अपठ्यत, अलिख्यत, अज्ञायत, अश्रूयत, अस्थाप्यत इत्यादीनि रूपाणि भवन्ति। एतेषां वाक्यप्रयोगः कथं भवति। बालकेन पुस्तकम् अपठ्यत, मूर्खेण निन्दा अक्रियत, वाहनचालकेन सम्यक् वाहनम् अचाल्यत, चोरेण पेटिका अचोर्यत, बालिकया पुष्पम् अध्रियत, छायाचित्रग्राहकेण चित्रम् अगृह्यत, कुक्कुटेन धान्यम् अखाद्यत, मूषकेण वस्त्रम् अदश्यत। एतादृशानि वाक्यानि भवन्तः वदन्तु। भवान् वदतु। मया ग्रन्थाः अपठ्यन्त। उत्तमम्। भवान् वदतु। मया पत्राणि अलिख्यन्त। भवान् वदतु। तेन गजः आरुह्यत। मया पुष्पमाला अद्रियत। मया हारः अक्रीयत। मात्रा वार्ताः अश्रूयन्त। मया रोटिकाः अखाद्यन्त। तया पत्रम् अचीयत। रमेशेन नगरम् अगम्यत। रचनया वेणी अरच्यत। गुरुणा शिष्यो अपाठ्येताम्। मया लेखन्यः अस्थाप्यन्त। उत्तमम्। अगम्यत, अपठ्यत, अदीयत आदि कर्मणि लङ् लकार का रूप है। उनका वाक्यों में प्रयोग कैसे करना है यह भी आपने देखा है। इदानीम् अन्यमेकं प्रयोगं कुर्मः। अहं वाक्यानि वदामि, यथा बालकेन पुस्तकं पठ्यते। भवन्तः परिवर्त्य वदन्ति कर्मणि लङि मध्ये। बालकेन पुस्तकम् अपठ्यत। एवं क्रमेण एकवारम् अभ्यासं कुर्मः। तेन चायं पीयते। तेन चायम् अपीयत। तेन ग्रन्थः लिख्यते। तेन ग्रन्थः अलिख्यत। तेन घटी धार्यते। तेन घटी अधार्यत। तेन सस्यं दृश्यते। भवान् वदतु। तेन सस्यम् अदृश्यत। तया आपणः गम्यते। त्वया आपणः अगम्यत। तया आपणः अगम्यत। तया आपणः अगम्यत। तया करवस्त्रं स्थाप्यते। तया करवस्त्रम् अस्थाप्यत। इदानीम् अन्यमेकं प्रयोगं कुर्मः। भवन्तः वाक्यानि परिवर्त्य वदन्ति। भवतां साहाय्यार्थम् एकं फलकं स्थापयामि। अत्र कर्मणि वाक्यानि सन्ति। एतस्य लङ् रूपेण परिवर्तनं कृत्वा वाक्यानि वक्तव्यानि। यथा ग्रन्थकारेण ग्रन्थः रच्यते, ग्रन्थकारेण ग्रन्थः अरच्यत। एवं प्रकारेण भवन्तः परिवर्त्य वदन्तु। मया वस्त्रं क्षाल्यते। मया वस्त्रम् अक्षाल्यत। उत्तमम्। अध्यक्षेण सभा भूष्यते। अध्यक्षेण सभा अभूष्यत। चालकेन यानं चाल्यते। चालकेन यानम् अचाल्यत। कथाकारेण कथा श्राव्यते। कथाकारेण
तथा अश्राव्यत पंडितेन वेदः ज्ञायते पंडितेन वेदः अज्ञायत तया चित्राणि दृश्यन्ते तया चित्राणि अदृश्यन्त बहुवचने अस्ति अतः अदृश्यन्त पुनः एकवारं पूर्णतया अहं वदामि आरम्भे तया चित्राणि दृश्यन्ते तया चित्राणि अदृश्यन्त दात्रा धनं दीयते दात्रा धनम् अदीयत अग्निना गृहं दह्यते अग्निना गृहम् अदह्यत गुरुणा धर्मः बोध्यते गुरुणा धर्मः अबोध्यत समीचीनम् एवं भवन्तः लङ्लकारे कर्मणि प्रयोगे अपि रूपाणि अपि ज्ञातवन्तः वाक्यप्रयोगमपि ज्ञातवन्तः। मैं समझता हूँ कि अब आप कर्मणि लंग लकार के प्रयोग से परिचित हो गए हैं। इसके बारे में और भी अभ्यास हम अगले पाठ में करेंगे। वयम् इदानीम् एकं सुभाषितं शृणुमः। विषं विषेण व्यथते विषं विषेण व्यथते वज्रं वज्रेण भिद्यते वज्रं वज्रेण भिद्यते गजेन्द्रो दृष्टसारेण गजेन्द्रो दृष्टसारेण गजेन्द्रेणैव बध्यते गजेन्द्रेणैव बध्यते विषं विषेण व्यथते वज्रं वज्रेण भिद्यते गजेन्द्रो दृष्टसारेण गजेन्द्रेणैव बध्यते गजेन्द्रेणैव बध्यते। श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। विषं नाशयितुं विषस्य एव उपयोगः क्रियते। वज्रस्य भेदनार्थं वज्रस्य एव उपयोगः क्रियते। अयसा वा अन्येन लोहेन वा वज्रस्य भेदनम् असाध्यम्। मदमत्तस्य गजस्य ग्रहणार्थं महान् गजः एव अपेक्षितः भवति। एवं प्रबलस्य सम्मुखीकरणार्थं प्रबलः एव अपेक्षितः भवति। सुभाषित का अर्थ विष का निवारण करने के लिए विष का ही उपयोग करना चाहिए। वज्र का भेदन सिर्फ वज्र से ही हो सकता है और हाथी का बंधन हाथी से ही हो सकता है। कहने का तात्पर्य यह है कि बलवान का मुकाबला बलवान ही कर सकता है, ना कि सामान्य। इदानीं वयम् एकां कथां शृणुमः। तुकारामः प्रसिद्धः साधुः। सः स्वयं दारिद्र्यम् आलिङ्ग्य कर्मकरवृत्त्या जीवनं करोति स्म। तस्य सम्पत्ति इत्युक्ते एकं लघु छिन्नं भिन्नं कुटीरं। कुटीरे पञ्चशाणि मृण्मयानि पात्राणि। तस्य मातुलः काञ्चित् महिषीं दत्तवान् आसीत्। सा यत्किञ्चित् क्षीरं यद् ददाति स्म तत्र यथेष्टं वत्साय दत्त्वा अवशिष्टं स्वगृहजनाः उपयोगं कुर्वन्ति स्म। एवं तस्य अत्यन्तं सरलं जीवनं। रात्रिकाले सः देवमन्दिरे कीर्तनां करोति स्म, भक्त्या नर्तनं करोति स्म। कदाचित् कश्चन चोरः तुकारामस्य कीर्तनकाले एव
तुकारामस्य गृहं प्रविष्टवान्। तुकारामस्तु इदानीं मन्दिरे अस्ति। एषः तस्य गृहं प्रविश्य महिषीं चोरितवान्। ग्रामात् सुदूरं गतवान् च। तदा भगवतः प्रेरणया तस्य हृदये ईषदिव स्पन्दः जातः। तस्य मनसि सम्भ्रमः उत्पन्नः। अहं कञ्चन दोषं कृतवान्। सः स्विन्नः च देवं प्रार्थितवान्, क्षमां च याचितवान्, तथापि तस्य मानसिकं समाधानं न प्राप्तमेव। अन्ते सः चोरितां महिषीं स्वामिने प्रत्यर्पयितुं सङ्कल्पं कृतवान्। तदा तस्य मनसि समाधानं जातम्। सः महिषीं स्वीकृत्य पुनः तस्याः स्थाने एव बद्ध्वा पलायितुम् आरब्धवान्। तदा दैवस्य प्रेरणया हृदि एव एका उक्तिः स्फुरिता, केवलं प्रत्यर्पणेन न अलम्, साक्षात् तुकारामः प्रार्थनीयः, मया दोषः कृतः क्षन्तव्योऽहम् इति। तदनुगुणम् एषः चोरः मन्दिरं गतवान्। तत्र कीर्तनं प्रचलति स्म। कीर्तनस्य अन्तिमे भागे एषः चोरः गत्वा तुकारामं प्रणम्य निवेदितवान्, एवं मया महिषी चोरिता, परन्तु एषः दोषः इति ज्ञातः, अतः तां महिषीं पुनः तस्य स्थाने एव बद्धवान् अस्मि इति। तदा तुकारामः उक्तवान्, नैव भवतः आवश्यकता अस्ति महिष्याः, भवान् महिषीं नयतु। परन्तु चोरः न अङ्गीकृतवानेव। तदा तुकारामः आत्मनिरीक्षाम् आरब्धवान्। चोरस्य महिष्याः आवश्यकता अस्ति, अतः सः मम गृहं प्रविष्टवान्, अतः एषा महिषी मम नैव, तस्याः क्षीरस्य उपयोगं कर्तुं मम अधिकारः एव नास्ति, अतः निर्धनः चोरः एव महिष्याः अधिकारी भवितुमर्हति। अतः इतः परं क्षीरस्य उपयोगः अस्माकं गृहे नास्ति, केवलं निर्धनेभ्यः बालेभ्यः एव क्षीरं दीयते इति सङ्कल्पं कृतवान्। अनन्तरदिनादारभ्य तस्य गृहजनाः महिष्याः क्षीरस्य उपयोगमेव न कृतवन्तः। समग्रं क्षीरं निर्धनेभ्यः बालेभ्यः सः वितीर्णवान्। अहो, कीदृशी आत्मनि कठोरता! कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं समाप्त होता है। अगले पाठ में फिर मिलेंगे। तब तक के लिए धन्यवाद।